श्रीगुरुभ्यो नमः। श्रीदक्षिणामूर्तिदशकम्। पुन्नागवारिजातप्रभृतिसुमस्रग्विभूषितग्रीवः पुरगर्वमर्दनचणः पुरतो मम भवतु दक्षिणामूर्तिः। पूजितपदाम्बुजातः पुरुषोत्तमदेवराजपद्मभवैः पूगप्रदः कलानां पुरतो मम भवतु दक्षिणामूर्तिः। हालाहलोज्ज्वलगलः शैलादिप्रवरगणैर्वीतः कालाहं कृतिदनलः पुरतो मम भवतु दक्षिणामूर्तिः। कैलासशैलनिलयो लीलालेसेन निर्मिताजाण्डः बालाब्जकृतावतंसः पुरतो मम भवतु दक्षिणामूर्तिः। शैलाजितकुन्ददुग्धोलोलः शैलाधिराजतनयायां फालविराजद्वह्निः पुरतो मम भवतु दक्षिणामूर्तिः। न्यग्रोधमूलवासी न्यत्कृतचन्द्रो मुखाम्बुजातेन पुण्यैकलभ्यचरणः पुरतो मम भवतु दक्षिणामूर्तिः। मन्दार आनतततेर्बृन्दारकबृन्दवन्दितपदाब्जः वन्दारुपूर्णकरुणः पुरतो मम भवतु दक्षिणामूर्तिः। मुक्तामालाभूषस्त्यक्तासप्रवरयोगिभिः सेव्यः भक्ताखिलेष्टदायी पुरतो मम भवतु दक्षिणामूर्तिः। मुद्रामालामृतघट पुस्तकराजत्कराम्भोजः मुक्तिप्रदाननिरतः पुरतो मम भवतु दक्षिणामूर्तिः। स्तोकार्चनपरितुष्टः शोकापः पादपङ्कजस्मरणः लोकावनकृतदीक्षः पुरतो मम भवतु दक्षिणामूर्तिः। इति श्रीसच्चिदानन्दशिवाभिनवनृसिंहभारतीस्वामिभिः विरचितं श्रीदक्षिणामूर्तिदशकं सम्पूर्णं शुभम्।